ओम श्री नारायणाय नमः। आज आप दिव्य नारायण सूक्त स्तोत्र श्रवण करने वाले हैं। नारायण सूक्त भगवान श्री हरि विष्णु की कृपा पाने के लिए विशेष माना जाता है। भगवान श्री हरि के चरणों में बैठकर शांत मन से श्री नारायण सूक्त का जो व्यक्ति पाठ करता है या इस सूक्त पाठ को श्रवण करता है, निश्चित ही मानिए कि उसके मन को शांति मिलती है, धन सौभाग्य की प्राप्ति होती है और जीवन के समस्त प्रकार के कष्ट दूर होते हैं। नारायण सूक्त में भगवान विष्णु श्री हरि की महिमा और शक्ति का वर्णन किया गया है। इसका एक पाठ यदि हम करना शुरू कर देते हैं तो हमारे जीवन से समस्त प्रकार के कष्ट, संकट, विघ्न, विपत्ति समाप्त हो जाते हैं, ग्रह बाधा शांत होती है और भगवान श्री हरि की कृपा से सभी प्रकार की शत्रुओं पर विजय प्राप्त होती है, रोग दोष और शोक समाप्त होते हैं। चलिए सुनते हैं श्री हरि नारायण सूक्त, जो कि हमने लगातार श्रवण के लिए उपलब्ध कराया है। सुनते रहिए और भगवान श्री हरि से प्रार्थना करिए कि उनकी कृपा प्राप्त हो और जीवन से समस्त प्रकार की व्याधियां दूर हों। सुनते रहिए। नारायण सूक्तम्। ओम सहस्रशीर्षदेवं विश्वाक्षं विश्वशंभुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण हरिं विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर शाश्वत शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविसमुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रतीकासो हृदयं चाप्यधोमुखम् अधोनिष्ठया वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततशिलाभिस्तुलं बत्याकोशसन्निभम् तस्यान्ते सुशिरसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः शोग्रभुगे बिभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतु यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र परमेश्वराट् ऋतुसत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायण सूक्तम्। ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय। नारायण सूक्तम्। ओम सहस्रशीर्षदेवं विश्वाक्षं विश्वशंभुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण हरिं विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर शाश्वत शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं
परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविसमुद्रेन्तं विश्वसम्भुवम् पद्मकोशप्रतीकासो हृदयं चाप्यधोमुखम् अधोनिष्ठया वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत सन्ततशिलाभिस्तुलं बत्याकोशसन्निभम् तस्यान्ते सुशिरसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः शोग्रभुगे बिभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतु यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीता भास्वत्तरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र परमेश्वराट् ऋतुसत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायणसूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायणसूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वसम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण हरिं विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवते पतिं विश्वस्यात्मेश्वर शाश्वत शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविसमुद्रेन्तं विश्वसम्भुवम् पद्मकोशप्रतीकासो हृदयं चाप्यधोमुखम् अधोनिष्ठया वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत सन्ततशिलाभिस्तुलं बत्याकोशसन्निभम् तस्यान्ते सुशिरसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः शोग्रभुगे बिभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः
ऊर्ध्वमधासायि रश्मेयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतु यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीताभास्वत्तरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र परमेश्वराट् ऋतुसत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायणसूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायणसूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण हरिं विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर शाश्वत शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविसमुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रतीकासो हृदयं चाप्यधोमुखम् अधोनिष्ठया वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततशिलाभिस्तुलं बत्या कोशसन्निभम् तस्यान्ते सुशिरसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः शोग्रभुगे बिभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधासायि रश्मेयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतु यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीताभास्वत्तरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र परमेश्वराट् ऋतुसत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायणसूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायणसूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम्
अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणा हरिं विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर शाश्वत शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविसमुद्रेन्तं विश्वसम्भुवम् पद्मकोशप्रतीकासो हृदयं चाप्यधोमुखम् अधोनिष्ठया वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत सन्ततशिलाभिस्तुलं बत्याकोशसन्निभम् तस्यान्ते सुशिरसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः शोग्रभुगे बिभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतु यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीता भास्वत्तरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र परमेश्वराट् ऋतुसत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायणसूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायणसूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वसम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणा हरिं विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर शाश्वत शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविसमुद्रेन्तं विश्वसम्भुवम् पद्मकोशप्रतीकासो हृदयं चाप्यधोमुखम् अधोनिष्ठया वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत
सन्ततशिलाभिस्तुलं बत्याकोशसन्निभम् तस्यान्तेषु शिरसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः शोग्रभुगे बिभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतु यदमध्यस्था विद्युल्लेखेव भास्वरा निवारशूकवत्तन्वी पीताभास्वत्तरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र परमेश्वराट् ऋतुसत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायणसूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायणसूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण हरिं विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवति पतिं विश्वस्यात्मेश्वर शाश्वत शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविसमुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रतीकासो हृदयं चाप्यधोमुखम् अधोनिष्ठया वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततशिलाभिस्तुलं बत्याकोशसन्निभम् तस्यान्तेषु शिरसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः शोग्रभुगे बिभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतु यदमध्यस्था विद्युल्लेखेव भास्वरा निवारशूकवत्तन्वी पीताभास्वत्तरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र परमेश्वराट् ऋतुसत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायणसूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय
नारायणसूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण हरिं विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवते पतिं विश्वस्यात्मेश्वर शाश्वत शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविसमुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रतीकासो हृदयं चाप्यधोमुखम् अधोनिष्ठया वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत सन्ततशिलाभिस्तुलं बत्याकोशसन्निभम् तस्यान्ते सुशिरसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः शोग्रभुगे बिभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः सायि रश्मयस्तस्य सन्तताः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतु यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीता भास्वत्तरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र परमेश्वराट् ऋतुसत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायणसूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय नारायणसूक्तम् ॐ सहस्रशीर्षदेवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायण हरिं विश्वमेवेदं पुरुषस्तद् विश्वमुपजीवते पतिं विश्वस्यात्मेश्वर शाश्वत शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविसमुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रतीकासो हृदयं चाप्यधोमुखम् अधोनिष्ठया वितस्यान्ते
नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत सन्ततशिलाभिस्तुलं बत्याकोशसन्निभम् तस्यान्ते सुशिरसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः शोग्रभुगे बिभजन् तिष्ठन्नाहारमजरः कविः तिर्यगूर्ध्वमधः सायि रश्मेयस्तस्य सन्तताः सन्तापयति स्वं देह मापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतु यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीता भास्वत्तरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र परमेश्वराट् ऋतुसत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति नारायणसूक्तम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय